ओम स्थिरस्थाणु प्रभुर्भीम प्रवरो वरदोवर सर्वात्मा सर्वविख्यात सर्वकरो भव जटी चर्मी शिखंडी च सर्वांग सर्वभावन हरश्च हरिणाक्षश्च सर्वभूत हरः प्रभु प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोचरोर्दन अभिवाद्यो महाकर्मा तपस्वी भूत भावन उन्मत्त वेश प्रच्छन्न सर्वलोक प्रजापति महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनु लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दिभिः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्र साधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरद्र्या नमस्कर्ता मृगवाणार्पणो नगः महातपा घोरतपा अदीनो दीन साधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्य महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वासा काम एव च मन्त्रविद्परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी वाणहस्तः कपालवान् अशनीशतघ्नी खड्गी पट्टिशी चायुधी महान् श्रुवहस्तः सुरूपश्च तेजस्तेजकरो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थकृष्ण एव च श्रृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायीनभस्थलः त्रिजटी चीरवासाश्च रुद्रसेनापतिर्विभुः अहश्चरो नक्तञ्चरस्तिग्ममन्युः सुवर्चसः गजहादैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्मास्वरावृतः कालयोगी महानादः सर्वकामश्चतुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुचरः स्वर्भाणुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपापाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रियः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुमहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्ण स्थितिर्विभुः सुतीक्ष्णदर्शनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगा पीडवाहनः तीक्ष्णतापश्च हर्यश्च सहायः कर्मकालवित् विष्णुः प्रसादितो यज्ञः समुद्रो वणवामुखः हुताशन सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनम् सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगोवली वैणवी प्रणवी ताली खली कालकटङ्कटः नक्षत्र विग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजोबलचारी च महीचारी श्रुतस्तथा सर्वतूर्यनिनादी च सर्वतो ह्यपरिग्रहः व्यालरूपो गुहावासी गुहो माली तरङ्गवित् त्रिदशस्त्रिकालधृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्व सुरेन्द्राणाम् युधि शत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो ह्यतुल्यो यज्ञभागवित् सर्ववासः सर्वाचारी दुर्वासा वासवोमरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षविशारदः सङ्ग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवशोखगः रौद्ररूपोऽशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्वावासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनकामो ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमुस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवत् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च
लिंगाध्यक्ष सुराध्यक्षो योगाध्यक्षो युगावह बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासस्य कल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भ वैदम्भो वश्यो वशकरो कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषध अक्षरम् परमम् ब्रह्म बलवच्छत्रु एव च नीतिर्ह्यनीति शुद्धात्मा शुद्ध्यो मान्यो गतागतः बहुप्रसाद सुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मंत्रकारो विद्वान् समरमर्दनः महामेघ निवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो ह्यतिधूम्रो हुतो हविः वृषणः शंकरो नित्यं वर्चसी धूमकेतनः नीलस्तथांगलुब्धश्च शोभनो निरवग्रह स्वस्तिदः स्वस्ति भावश्च भागी भागकरो लघु उत्संगश्च महांगश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशा महामूर्धा महामात्रो महानेत्रा महाबलः महांतको महाकर्णो महोष्ठश्च महाहनु महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययोगिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवानः गंडली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रामिते क्षणः यजुः पादभुजो गुह्य प्रकाशो जंगमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कणकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिस्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तङ्कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च कूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थक्रियावस्थो विश्वकर्ममतिर्ज्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः कपिलक्कणिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो ह्यदितिस्तार्क्ष्य सुविज्ञेयः सुशारदः परश्वधायुधो देव अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वांगरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धन विमोचनः स यज्ञारि सकामारि महादंष्ट्रो महायुधः बहुधा निन्दितः शर्वः शंकरः शंकरोधनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्न्यो निलाभश्च चेकितानो हविस्तथा अजैकपाच्च कापालि त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुस्कन्दो वैश्रवनस्तथा धाता शक्राश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगोवायुरर्यमा सवितारविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः बिभर्वर्ण विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलो नलः बलवांश्चोपशान्तश्च पुराणः पुन्नचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भाचारी सर्वेषाम् प्राणिनाम् पतिः देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभवात्मा जगत्कालस्तालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहिता सर्वभूतानाम् निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम् प्रकृष्टारिर्महर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परिधीप्रतिखेचरः संयोगो वर्धनो वृद्धो युधि वृद्ध्यो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पदि युक्तश्च युक्तबाहुश्च देवो दिविसुपर्वणः आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वसुधा वर्तमानेज्यो वसुश्रेष्ठो महापतः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नाय स्तीर्थदेवो महारथः
निर्जीवो जीवनो मंत्रः शुभाक्षो बहुकर्कषः रत्नप्रभूतो रत्नांगो महार्णवनिपानवत् मूलं विशालो ह्यमृतो व्यक्ता व्यक्तस्तपोनिधि आरोहणोधिरोहश्च शीलधारी महायशा सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वदः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशी हरसुलोचनः विस्तारो लवनः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः विन्दुर्विसर्गः सुमुखः शरः सर्वायुधः स निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणाम् मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थालि ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षकुभो वज्रीशतजुहुवः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं तृककुन्मात्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्ड विनिर्माता शतघ्नी पापशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मि ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजा स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिर्वातरङ्गा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकार महाश्रगवी नीलमौलिः पिनाकधृक् उमापतिरुमाकान्तो जाह्नवी ध्रुगुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुहाश्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृक् सर्वपार्श्वमुखस्त्र्याक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिवसुरादित्यो विवस्मान् सवितामृतः व्यासः सर्गः सुसङ्क्षेपो विस्तरः पर्जयो नरः ऋतुः संवत्सरो मासः पक्षः सङ्ख्या समापनः कला काष्ठा लवा मात्रा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रम् प्रजावीजम् लिङ्गमाद्यस्तु निर्गमः सदसद्व्यक्तमव्यक्तम् पिता माता पितामहः स्वर्गद्वारम् प्रजाद्वारम् मोक्षद्वारम् त्रिविष्टपम् निर्वाणम् ह्यादनश्चैव ब्रह्मलोकपरागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणी देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजोमरः इज्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रसानाम् प्रभवो व्ययः गुहःकान्तो निजस्वर्गः पवित्रम् सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रुर्राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणाम् पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतोऽर्थोऽचिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परम् ब्रह्म भक्तानाम् परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् व्रताधिपः परम् ब्रह्म भक्तानाम् परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् ॐ श्रीशिवार्पणमस्तु।